अपृक्त एकाल् प्रत्ययः। अपृक्त एकाल् प्रत्ययः। अपृक्त एकाल् प्रत्ययः। तत्पुरुषः समानाधिकरणः कर्मधारयः। तत्पुरुषः समानाधिकरणः कर्मधारयः। तत्पुरुषः समानाधिकरणः कर्मधारयः। प्रथमानिर्दिष्टं समास उपसर्जनम्। प्रथमानिर्दिष्टं समास उपसर्जनम्। प्रथमानिर्दिष्टं समास उपसर्जनम्। एकविभक्ति चापूर्वनिपाते। एकविभक्ति चापूर्वनिपाते। एकविभक्ति चापूर्वनिपाते। अर्थवदधातुरप्रत्ययः प्रातिपदिकम्। अर्थवदधातुरप्रत्ययः प्रातिपदिकम्। अर्थवदधातुरप्रत्ययः प्रातिपदिकम्। कृत्तद्धितसमासाश्च। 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 ह्रस्वो नपुंसके प्रातिपदिकस्य। ह्रस्वो नपुंसके प्रातिपदिकस्य। ह्रस्वो नपुंसके प्रातिपदिकस्य। गोस्त्रियोरुपसर्जनस्य। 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 लुक्तद्धितलुकि। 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 इद्गोण्याः। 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 लुपि युक्तवद्व्यक्तिवचने। लुपि युक्तवद्व्यक्तिवचने। लुपि युक्तवद्व्यक्तिवचने। विशेषणानां चाजातेः। विशेषणानां चाजातेः। विशेषणानां चाजातेः। तदशिष्यं संज्ञाप्रमाणत्वात्। तदशिष्यं संज्ञाप्रमाणत्वात्। तदशिष्यं संज्ञाप्रमाणत्वात्। लुब्योगाप्रख्यानात्। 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 योगप्रमाणे च तदभावे दर्शनं स्यात्। योगप्रमाणे च तदभावे दर्शनं स्यात्। योगप्रमाणे च तदभावे दर्शनं स्यात्। प्रधानप्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात्। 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 कालोपसर्जने च तुल्यम्। कालोपसर्जने च तुल्यम्। कालोपसर्जने च तुल्यम्। जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम्। जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम्। जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम्। अस्मदोद्वयोश्च। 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 फल्गुनी प्रोष्ठपदानां च नक्षत्रे। फल्गुनी प्रोष्ठपदानां च नक्षत्रे। फल्गुनी प्रोष्ठपदानां च नक्षत्रे।